यत्ते सोमादाभ्यन्नामजागृहितस्मै ते सोम सोमाद स्वाहा वाजस्पत देववस्व वाजन्मृषा विष्णो अगुंशुभ्याङ्गभस्तिभूतो देवो देवानाम् पवित्रमसुजेषाम् भागोऽसि तेभ्यस्त्वा स्वाङ्कृतोऽसि मधुमतेर्महिषस्कृति विश्वेभ्यस्त्वेन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यो मनस्त्वाष्टोर्वन्तरिक्षमन्विहि स्वाहा त्वा सुभवः सूर्याय देवेभ्यस्त्वामरीचिभ्य जेषदे योनिः प्राणाय त्वा उपजामगृहेतोऽस्यन्तर्यच्छमघवन् पाहि सोममनुष्य रागस्तमिषोरजस्वान्तस्ते दधामिद्या वा पृथिवी अन्तरुर्वन्तरिक्षगुं सजोषा देवैरवरैः परेश्चान्तर्यामे मघवन्मादयस्त्वस्त्वाङ्कृतोऽसि मधुमतेर्नगिषस्कृति विश्वेभ्यस्त्वेन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यो मनस्त्वाष्टोर्वन्तरिक्षमन्विः स्वाहा त्वा सुभवः सूर्याय देवेभ्यस्त्वाणाय त्वा आवायो घोषसिति भावुपनः सहस्रम् ते निगितो विश्ववार उपो ते अन्धो मध्यमयामि यस्य देवदधिषे पूर्वपेयम् उपजामगृहीतोऽसि भाजभेत्येन्द्रवायो इमे सुताः उभप्रजोभिरागतमिन्दवो वा मुशन्ति उपरामगृहेतोषेन्द्रवायुभ्याहाम् द्वेषते योनिः सजोषाभ्याम् त्वा अयम् वा मित्रावरुणा सुतः सोमरितावृथा ममे दिहश्रुतगुम्भवम् उपरामगृहेतोषि मित्रावरुणाभ्याम् द्वेषते योनिरितायुभ्याहाम् त्वा याङ्कषा मधुमत्यश्विना सोऽमृतावती तया यज्ञम् मिमिक्षतम् उपजामगृहेतोऽस्यश्विभ्याहाम् द्वेषतेजो निर्माध्येभ्याम् त्वा प्रातर्युजौ विमुच्ये थामश्विना वेह गच्छतम् अस्य सोमस्य पीतरे उपजामगृहेतोऽस्यश्विभ्याहाम् द्वेषतेजो निरश्विभ्याहाम् त्वा अयम् वेनश्चोदयत्प्रश्निगर्भा ज्योजर्जरायोरजसो विमाने इममपागम् सङ्गमे सूर्यस्य शिशुम् न विप्रामतिभिरिहन्ति उपजामगृहेतोऽसि षण्डाय त्वैषतेजो निर्भीरताहम् पाहि तम् प्रत्नथा पूर्वथा विश्वथेमथा ज्येष्ठतादिम्बर्हिषदकम् सुवर्मिदम् प्रतीचीनम् भृजनम् दोहसे विराशञ्जगन्तमनुजा सुवर्धसे उपजामगृहेतोऽसि मर्काय त्वैषतेजो निः प्रजाः पाहि ये देवादिव्येकादशस्थपृथिव्या मध्येकादशस्थाः सुषतो महिनैकादशस्थ दे देवायज्ञमिमम् दुषग्धमुपजामगृहेतोऽस्याग्रयणोऽसि स्वाहाग्रयणो जिन्वयज्ञम् जिन्वयज्ञपदिमभि समनापाहि विष्णुस्त्वाम् पाहि विषन्वम् पाहीन्द्रियेणैष देवो निर्विश्वेभ्यस्त्वा देवेभ्यः त्रयश्च गणिनो रुजन्तो दिवगम् रुद्राः पृथिवीम् च सचन्ते एकादशासो अप्सुषदः सुतगुम् सोमम् दुषन्तागुम् सवनाय विश्वे
उपजापगृहीतोऽस्याग्रगणोऽसि स्वाहाग्रगणो जिन्वदज्ञम् जिन्वदज्ञपतिमभिसवनापाहि विष्णुस्त्वाम् पादविशन्वम् पाहीन्द्रिदेनैष तेजोनिर्विश्वेभ्यस्त्वा देवेभ्यः उपजामगृहीतोऽसीन्द्राय त्वा बृहद्वते वयस्वदमुक्थानि वैगत्तयन्द बृहद्वदस्तस्मै त्वा विष्णवे त्वैष तेजो निरिन्द्राय त्वोक्थानि वे मूर्धानम् दिवो अरतिम् पृथिव्या वैश्वा नरमृदाय जातमग्निम् कविगौ सम्राजमदिचिञ्चनानामासन्नापात्रम् जनयम् ददेवाः उपजामगृहीतोऽस्यग्नजे त्वा वैश्वानराय ध्रुवोऽसिध्रुवक्षितिर्ध्रुवाणाम् ध्रुवतमोच्छुतानामच्युतक्षिप्तमदेश तेजोनिरग्नजे त्वा वैश्वानराय मधुश्च माधवश्च शुक्रश्च शुचिश्च नभश्च नभस्यश्चेषश्चोर्जश्च सहश्च हस्यश्च तपश्च तपस्यश्चोपजामगृहीतोऽसि सकुं सर्पोऽस्यगुम्हस्पत्यायत्वा इन्द्राग्ने आगतगुं सुतङ्गेर्धर्णभोवरेण्यम् अस्य पादम् धृजेषिता उपजामगृहीतोऽसीन्द्राग्निभ्याम् त्वेष तेजो निरिन्द्राग्निभ्याम् त्वा होमासश्च ऋषणे धृतो विश्वे देवास आगता दाश्वागुंसो दाशुषः सुतम् उपजामगृहीतोऽसि विश्वेभ्यस्त्वा देवेभ्य देश तेजो निर्विश्वेभ्यस्त्वा देवेभ्यः मरुत्वम् तम् ऋषभम् वा वृधानमगवालिम् दिव्यगम् शासमिन्द्रम् विश्वासाहमवसे नूतनायोग्रगम् सहोदामिहतगम् हुवेम उपजामगृहीतोऽसीन्द्राय त्वा मरुत्वत देश तेजो निरिन्द्राय त्वा मरुत्वते इन्द्रमरुत्वदिह पाहि सौमेङ्गथाशार्ध्याते अपि वस्तुतस्य तव प्रणेते तव षोडशम् मन्नाविवासन्ति कवलस्तु जज्ञाः उपजामगृहे दोषेन्द्राय त्वा मरुत्वदेश तेजो निरिन्द्राय त्वा मरुत्वदे मरुत्वागुम् इन्द्रमृषभोरणानपि वासोममनुष्पथम् मदाय आसिञ्चस्व जठरे मध्वपोर्मिन्वगम् राजासि प्रतिमस्सुदानाः उपजामगृहे दोषेन्द्राय त्वा मरुत्वत देश तेजो निरिन्द्राय त्वा मरुत्वते महागुम् इन्द्रो यपोजसा पर्जन्यो वृष्टिमागुम् इव स्तोमैर्वत्सस्य वावृधे उपजामगृहे दोषि महेन्द्राय त्वैष तेजो निर्महेन्द्राय त्वा महागुम् इन्द्रो नृपदाचर्षणि प्रा उतद्विपरः अमिनः सहोभिः अस्मद्रियग्वावृथे वीर्यायोरुः पृथः सुकृतः कर्तृभिर्भूत् उपजामगृहे दोषि महेन्द्राय त्वैष तेजो निर्महेन्द्राय त्वा कदाचनस्तरेरसिनेन्द्रसश्चसि दासुषे उपोपेन्मघबन्धोजगिन्नु ते दानम् देवस्य पृच्छ्यते उपजामगृहे दोस्यादित्येभ्यस्त्वा कदाचन प्रयच्छ स्विभे निपासि जन्मनि तुलेजादित्यसवनम् दयन्द्रियमादस्थापमिदम् दिवि यज्ञो देवानाम् वृत्तेति सुम्नमादित्यासो भवता मृडयन्तः आवोर्वाचे सुमतिर्भवृत्याधिगुम्भोश्चिद्यावनिभो वित्तरासत् विपस्व आदित्यैषते सोमवेधस्तेन मन्दस्वतेन तृप्यतृप्यास्वते हयम् तर्पजिता रोजा दिव्या वृष्टिस्तजात्वा श्रीणामि वाममद्यसवितर्वाममुश्वो दिवे दिवे वाममस्मभ्यगुंसावि वामस्य हि क्षयस्य देवघोरे रजाधुजा वामभाजस्याम उपरामगृहे दोषि देवाय त्वा सवित्रे अलब्धेभिः सवितः पादुभिष्पगुम् शिवेभिरद्य परिपाहि नोगयम् हिरण्यजिह्वस्तु विदायनम् यसे रक्षामागिर्नो अशगुम् सरे सदा उपजामगृहे दोषि देवागत्वा सवित्रे हिरण्यपाणिमोदरे सवितारमुपह्वये स चेत्ता देवता पदम् उपजामगृहे दोषि देवागत्वा सवित्रे
सुशर्मा सुप्रतिष्ठानो बृहदुक्षेणमदेशतेजो निर्विश्वेभ्यस्त्वा देवेभ्यः बृहस्पतिश्रुतस्य च इन्दो इन्द्रियापदः पत्ने वन्दं ग्रहं गृह्णां यज्ञा पत्ने वा सजोर्देवेन त्वष्ट्रा सोमं स्वाहा हरिरसि हरियो जनो हरियो स्थादा वज्रस्य भर्ता प्रेतादस्कते देव सोमेष्टकजुषस्तुतस्तोमस्य शस्तोर्थस्य हरिमन्दं ग्रहं गृह्णामि हरेस्थ हरियोर्धाना सहसोमागिन्द्राय स्वाहा अग्नहायोगम् शिपवसासुवोर्जमिषञ्चनः आरे बाधस्वदुच्छुनाः उपयामगृहेतोऽस्यग्नजे त्वा तेजस्वतरेषतेजो निरग्नजे त्वा तेजस्वते उत्तिष्ठन्नोजसा सह वेद्वा शिप्रे अवेपजः सोममिन्द्रशमो सुतम् उपयामगृहेतोऽसीन्द्रायत्वौजस्वतजेषतेजो निरिन्द्रायत्वौजस्वते तरणिर्विश्वदर्शतो ज्योतिष्कृतसि सूर्य विश्वमाभासिरोचनम् उपयामगृहेतोऽसि सूर्यायत्वाभ्राजस्वतजेषतेजो निःसूर्यायत्वाभ्राजस्वते आप्यारस्वमरिन्दमसोमविश्वाभिरोतिभिः भवानः सप्रथस्तमः ये युष्टे जे पूर्वतराम पश्यन् यच्छन्ते पुषसम्मत्या सह अस्माभिरोनुप्रतिचक्ष्या भूतो तेजम् द्विजे अपरेषु पश्यान् ज्योतिष्मतेन् त्वा साधयामि ज्योतिष्कृतम् त्वा साधयामि ज्योतिर्मिदम् त्वा साधयामि भास्वतेन् त्वा साधयामि ज्वलन्तेन् त्वा साधयामि मल्मला भवन्तेन् त्वा साधयामि दीप्यमानाम् त्वा साधयामि रोचमानान् त्वा साधयाम्यजस्रान् त्वा साधयामि बृहज्योतिषम् त्वा साधयामि बोधयन्तेन् त्वा साधयामि जागृतेन् त्वा साधयामि प्रयासादस्वाहा दासादस्वाहा विजासादस्वाहा संयासादस्वाहोद्यासादस्वाहा पयासादस्वाहा सुजयस्वाहा शोकादस्वाहा दप्यत्वये स्वाहा दपदे स्वाहा ब्रह्महत्याजे स्वाहा सर्वस्मै स्वाहा चित्तकम् सन्तानेन भवै यज्ञा रुद्रन्दनिम् ना पशुपतिग्रस्थोरहृदयेन रुद्रम् लोहितेन सर्वम् मतस्नाभ्याम् महादेव मन्तः पाश्वेनौषिष्ठहनकम् शृङ्गे निकोश्याभ्याम् आदिष्ठव्रत्रहम् रसंयुक्ता ते ब्रह्मणा हरे अर्वाचे नगुम् सुते मनोग्रावागृणोतु भग्नुना उपजामगृहे दोषेन्द्रायत्वा षोडशिन देशतेजो निरिन्द्रायत्वा षोडशिनेः इन्द्रमिद्धरे वहतो प्रतिधृष्टशवसमृषेणाम् च स्तुतेरुपयज्ञम् च मानुषाणाम् उपजामगृहे दोषेन्द्रायत्वा षोडशिन देशतेजो निरिन्द्रायत्वा षोडशिनेः सोमयन्द्रदेशविष्ठधृष्णवागहे ृजगौरधस्वर्जन्नरश्मिभिः उपजामगृहे दोषेन्द्रादत्त्वा षोडशिन देशतेजो निरिन्द्रायत्त्वा षोडशिनेः सर्वस्य प्रतिशेवरे भूमिस्त्वोपस्थाधिता स्योनास्मे सुषदा भवयच्छास्मे शर्म सप्रथाः उपजामगृहे दोषेन्द्रायत्त्वा षोडशिन देशतेजो निरिन्द्रायत्त्वा षोडशिनेः महागुम्निन्द्रो वज्रबाहुः षोडशे शर्म यच्छतु स्वस्तिना मुखवाकरो दुहन्तु पाप्मानिल्योऽस्मान्वेष्टे उपजामगृहे दोषेन्द्रायत्त्वा षोडशिन देशतेजो निरिन्द्रायत्त्वा षोडशिनेः सदोषायम् रसगणामरुद्भिः सोमम् पिबवृत्रहंसोर विद्वान् जहि शत्रोगम् रपमृधो नुदस्वाथाभयम् गृणुहि विश्वतो नः उपजामगृहे दोषेन्द्रायत्त्वा षोडशिन देशतेजो निरिन्द्रायत्त्वा षोडशिने उदुत्यम् जातवेदसम् देवम् वहन्ति केतवः ऋषे विश्वाय सूर्यम्
चित्रम् देवानामुदघादने कञ्चक्षुर्मित्रस्य वरुणस्याग्नेः प्राद्यावा पृथिवे अन्तरिक्षकम् सूर्य आत्मा जगतस्तस्थुषस्य अग्नेनय सुपथाराजे अस्मान् विश्वानि देव वजुनानि विद्वान् योऽध्यस्मज्जुहुराणमे नो भोजिष्ठान् ते नम मुक्तिम् विधेम दिवम् गच्छ सुभः पदरूपेण वो रूपमध्यैमिमयसावयः तुथो वो विश्ववेदा विभजतु वरिषिष्ठे अधिनाके एतत्ते अग्ने राधायति सोमच्युतम् तन्मित्रस्य पथा न गर्तस्य पथा प्रेतचन्द्रदक्षिणा यज्ञस्य पथा सुविदा न गन्तेर्ब्राह्मणमद्यराध्या समृषिमाजम् पितृमन्तम् वैद्रमत्यकुम् सुधातु दक्षिणम् विशुभः पश्यव्यन्तरिक्षयत स्वसदस्यैरस्मद्दारात्रा देवत्रागच्छतमधुमते प्रधाता रमापि सदा नवहायास्मान् देवजाने चेत सुकृताङ्गोकेशेतदतन्नः सग्स्कृतम् धाता रातिः स विदेतञ्जुषन्ताम् प्रजापतिर्निधिपतिर्नो अग्निः अष्टा विष्णुः प्रचरासगुण्डराणो यजमानाय द्रविणम् दधातु समिन्द्रणो मनसा नेशगोभिः सगम् सौरभिर्मघवान् सर्गस्वस्त्या सम्ब्रह्मणा देवगतयदस्ति सन्देवानागुम् सुमत्या यज्ञजाना संवर्चसापयसा सन्तनोभिरगन्महिमनसासगुम् शिवेन त्वष्टा नो अत्र वरिवः कृणो त्वनुपाष्टु तनुभो यद्विनिष्टम् यदद्यत्वा प्रयति यज्ञे अस्मिन्नग्ने होदारमवृणीमहेह ऋथगया ऋथगुताशमिष्ठाः प्रजानमि यज्ञमुपजाहि विद्वान् स्मगावो देवास्तदनमकर्मय आजग्मसवने दन्दुषाणाः शिवागुंसः प्रतिपागुंसश्च विश्वेऽस्मे धत्तवसवो वसूनि जानावह कुसतो देव देवान् तान् प्रेरयस्मे अग्ने सधस्थे वहमाना भरमाणा हवेगम् शिवसम् घर्मम् दिवमादिष्ठतानो यज्ञयज्ञम् गच्छ यज्ञपतिम् गच्छ स्वायोनिम् गच्छ स्वाहैषते यज्ञो यज्ञपते सहसोऽग्रवागः सुवेरस्वाहा देवा गातुमिदो गातुम् वित्वा गातुमिदमनसस्वलिमन्नो देव देवेषु यज्ञज्ञ स्वाहा वाचि स्वाहा वातेधाः उरुगम् हि राजावरुणश्चकारसौर्याजपन्थामन्वेतबाहु अवदेपादा प्रतिधातवे करुतापभक्ता हृदया विधश्चित् शतम् दे राजन् भिरदः सहस्रमुर्वेगम् भीरासुमधिष्ठे अस्तु बाधस्वद्वेषो निरृदिम्बराजेः कृतम् चिदेन प्रमुग्धस्मत् अभिष्ठितो वरुणस्य पाशोऽग्नेरनेकमप आविवेश अपान्नपात्प्रतिरक्षन् सुरुजन्तमेतमे समिधम् यक्ष्यग्ने प्रतिदेजिह्नाधितमुच्चरण्ये समुद्रे ते हृदयमप्स्वन्तः सन्द्वापि सन्तोषधेरुतापो यज्ञस्य त्वारज्ञपदे हविर्भिः सूक्तभागे नमो भागे विधेमावभृशनिचङ्गुणनिचेरुलसिनिचङ्गुणावदेवैर्देवकृतमेनो याडपमर्त्येर्मध्यकृतमुरोरानो देवकृशस्वाहि सुमित्रा न आपवोषधयः सन्तु दुर्मित्रास्तस्मै भूया सुर्योऽस्मान् वेष्टिजम् च भजन् विष्मो देवीरामदेशभो गर्भस्थम् वस्तु प्रेतकम् सुभृतमकर्म देवेषु नः सुकृतो ब्रूता प्रतिनितो वरुणस्य पाशः प्रत्यस्तो वरुणस्य पाशजेधोऽस्येधिषेमहि समिदसि तेजोऽसि तेजो मयिधेह्यपो अन्वचारिषकुम् रसेन समसृक्ष्महि पयस्वागुम् अग्न आगमन्तम् नासकम् सृजवर्चसा यस्त्वा हृदा गीर्णामन्यमानो मर्त्यम् मर्त्यो जोहवीमि जातवेदो यशो अस्मासुधे हि प्रजाभिरग्ने अमृतत्तमस्या यस्मै त्वकम् सुकृते जातवेदवो लोकमग्ने गृणवस्योनम् अश्विनकम् सपुत्रिणम् भीरवन्तम् गोमन्तकम् रजिन्नसते स्वस्ति त्वे सुपुत्रशवसो वृत्रम् कामकादयः न त्वामिन्द्रातिरिच्यते
भुक्थभुक्थे सोमजिन्द्रम् ममादनीचे नीचे भगवानगुम् सुता सह यदेकम् सबाधः पिडरन्नपुत्राः समानदक्षा अवसेहवन्ते अग्नेरसे न तेजसा जातवेदो विरोचसे भक्षो हामे भचातनः अपो अन्वचारिषगुम् रसेन समसृक्ष्महि पयस्वागम् अग्न आगमम् तम् मासगम् सृजवर्चसा वसुर्वसुपधिः गमस्यग्ने विधावसुः श्यामते सुमतामपि त्वामग्ने वसुपतिम् वसूनामभिप्रमन्दे अध्वरेषु राजन् त्वया वाजम् वाजयन्तो जलेमाभिश्यामवृत्सुतेर्मज्जानाम् त्वामग्ने वाजसातमम् विप्रावर्धन्ति सुष्ठुतम् स नो रास्व सुवीर्यम् अयम् नो अग्निर्वरिवः कृणोत्तरम् रथः पुरजयतु प्रभिन्दन् अजयगम् शत्रूञ्जयत चरषाणोऽयम् वाजम् जयतु वाजसाधौ अग्निनाग्निः समिध्यते कविद्बृहपतिर्युवा हव्यवाज्जुह्वास्यः त्वगृह्यग्ने अग्निना विप्रो विप्रणसान् सदा सखा सख्या समिध्यसे उदग्ने सुजजस्तव विज्योतिषा ॐ देवासुराः संयत्ता आसं ते देवाभिजयमुपयन्तोऽग्नौ वामं वसु संयदधते तमु नो भविष्यति यदि नो जेष्यन्ते तदग्न्यकामय ततेनापाक्रामत्तद्देवाभिजित्या वरुत्समाना अन्वाजं तदस्य सहसादित्सन्दसो रोधेभ्यदरोधेत्तद्रुद्रस्य रुद्रत्वं यदस्वशीगततप्रजतं हिरण्यमभवत्तस्माहाद्रजतगं हिरण्यमदक्षिण्यमश्रुजगं हिजो बलिः शतदादि पुरास्य संवत्सराद्गृहे ऋतं दिवस्माहाद्बलिः शतदे जगं सोऽग्निरब्रवेत्थाग्यसान्यथव इदमिति पुनराधेयं ते केवलमित्यब्रुवन् रघ्नवत्खलु सयत्यब्रवेद्यो मद्ये भत्यमग्निभा दधाताभिति तं भूषा धत्ततेन भूषाघ्नात्तस्मात् पौष्णाः पशववच्यन्ते तं त्वष्टा धत्तते धत्पष्टाघ्नात्तस्मात्त्वाष्टाः पशववच्यन्ते तं मनुराधत्ततेन मनुराध्नात्तस्मान्मानव्यः प्रजामुच्यन्ते तं धाता धत्ततेन धाताध्नोहात् संवत्सरो वे धाता तस्मात् संवत्सरं प्रजाः पशवो न प्रजागम् देवदेवम् पुनराधेयस्यर्थिम् वेदध्नात्येव योऽस्यैवम् बन्धुताम् वेदबन्धुमान् भवति भागभेदम् वा अग्निराहित यच्छमानः प्रजाम् वसून् यजमानः स्वपदोद्रावोद्वास्य पुनरादधेन भागभेदेनैवैन समर्थयत्तथो शान्तिरेवास्यैषा पुनर्वस्वो रादधेतैतद्वै पुनराधेयस्य नक्षत्रञ्ज पुनर्वसो स्वायामेवैनम् देवतायामाधाय ब्रह्मवर्चसे भवति दर्भैरादधात्यजादयामद्वाय दर्भैरादधात्यध्वजैवै नमोषधेभ्यो वरुध्याधत्ते पञ्चकपालः पुरोणासो भवति पञ्चवारतमऋतुभ्यदेवै नम वरुध्याधत्ते आवा एष यज्ञम् वशो नवपथिजोऽग्निमुद्वासयते पञ्चकपालः पुरोणाश भवति पान्तो यज्ञः पान्ताः पशवो यज्ञमेव पशो नवरुन्धे वीरः वा देश देवानाञ्जोऽग्निमुद्वासयते नवादेतस्य ब्राह्मणारिताय वः पुरान्नमक्षन् पञ्चो याज्यानुवाक्या भवन्ति पान्तो यज्ञः पान्तः पुरुषो देवानेव वीरण्यनपदायाग्निम् पुनराधत्ते सदाक्षरा भवन्ति सदा युः पुरुषः सदेन्द्रिय आयुष्येवेन्द्रिजे प्रतिष्ठति यद्वा अग्निराहितो नभ्यते ज्याजो भागजगन्निकामयमानो यदाग्नेजगम् सर्वम् भवति सैवास्यर्थिः संवादे तस्य गृहे माक्सृज्यते योऽग्निमुद्वासयते सवाचकम् सगम् सृष्टान्यजमान ईश्वरो न
विभक्तजो भवन्ति वाचो विधृत्यैति जपानस्यापराभावाच विभक्तिम् करोति ब्रह्मैव तदकरु पाकुम् सुजति कथा वामम् वसु विविधानो गोहजिकादृगेव तदग्निम् प्रतिष्ठकृतम् निराह कथा वामम् वसु विविधानः प्रकाशन्दिगमिषति तादृगेव तद्विभक्तिमुक्त्वा प्रजानेन बहत्करोत्यागतनादेव नैति गजमानो वै पुरोडासः पशवजेते आहुतेजनभितः पुरोडासमेते आहुतेजुहो दिगजमानमेवो भयतः पशुभिः परिगृह्णाति कृतयजः सम्भृत सम्भारयद्याहुर्न सम्भृत्याः सम्भारा न यजः कर्तव्यमित्यसो खलु संवृत्या एव सम्भाराः कर्तव्यङ्गजरुजज्ञश्च समृद्धे पुनर्निष्कृतो रथो दक्षिणा पुनरच्छ्रोतम् पुनरच्छृष्टो नड्वान् पुनराधेजस्य समृद्धे सप्तते अग्ने समिधः सप्त जिह्वालित्यग्निहोत्रम् जुहोदयत्रयत्रैवास्यन्यक्तम् तदेवै नमवरुन्धे वीरहावादेश देवानाग्निमुद्भासकते तस्य वर्णदेवर्णजादाहाग्निवारुणमेकादशकपालमननर्मपेद्यम् चैवहम् दिगश्चाहास्यर्णजात्तौ भागतेन प्रेणाभिनार्तिमार्च्छदिगजमानः भौमिर्भोम्नाद्यौर्वरिणान्तरिक्षम् महित्वा उपश्चेते देव्यदिदेऽग्निमन्नादमन्नाद्यायादधे भायङ्गौः कृष्णिरक्रमे दशनन्मातरम् पुनः पितरम् च प्रजन् सुवः त्रिगुंशद्धामविराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानद्यन्तश्चरति लोचना यघ्रम् महिषः सुवः यत्वा क्रुद्धः परोपमन्युना यदवत्या सुकल्पमग्ने दत्तव पुनस्त्वोद्दीपयामसि यत्ते मन्युपलोक्तस्य पृथिवे मनुदध्वसे आदित्या विश्वे तद्देवावसवस्य समाभरन् मनो ज्योतिर्जुषदामाज्यम् यच्छिन्नै यज्ञकंसमिमम् दधातु बृहस्पतिस्तनुता विमन्नो विश्वे देवादिहमादिगन्ताम् सप्तते अग्ने समिधः सप्त जिह्वाः सप्त ऋषयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा गजन्ति सप्तजो नैरावृणस्वाघृतेन पुनरोर्जानिवर्तस्थ पुनरग्नजिषायुषा पुनर्नः पाहि विश्वतः सहरैर्यानि वर्तस्वाग्ने पिन्वस्वधारया विश्वक्ष्रिया विश्वतस्परे लेकस्सलेकः सुलेकस्तेन आदित्या आद्यञ्जुषाणाभिगन्तु केतस्सकेतस्सुकेतस्तेन आदित्या आद्यञ्जुषाणाभिगन्तु विवस्वागुम् अतिधर्देवज्योतिस्तेन आदित्या आद्यञ्जुषाणाभिगन्तु भोगिर्भोम्नाद्यौर्वर्णेत्याहाशिषैवै नमाधत्ते सत्त्वा वैतीर्यम् सोमन्यन्त सरेतङ्गशर्मेरः कार्द्रवेजो मन्त्रमवश्यत्ततो वैते शीर्णास्तनूरपाघ्रत सर्पराज्ञ्यार्घर्गारिहपत्यमादधादि पुनर्नवमेवेन भजरम् कृत्वा धत्ते छोभूतमेव पृथिवे मन्नाद्यन्नोपानमत्सैतम् मन्त्रमवश्यत्ततो वेदान ्यमुपानमद्यच्छत्पराज्ञजार्भिर्गार्हमत्यमादधात्यन्नाद्यस्यावरुध्यासो अस्यामेवैनम् प्रतिष्ठितमाधत्ते जत्वा क्रुद्धः परोपमेत्याः मन्हत एवास्मै तत्पुनस्त्वोद्दीपजामसेत्याह समिन्धदेवैनैयत्ते मन्युपरोक्तस्येत्याह देवताभिरेवैनगुम् संभरति विवारे तस्य जग्निश्छिद्यते यो ग्निमुद्वासगते बृहस्पतिमत्यर्चोपतिष्ठते ब्रह्म वै देवानाम् बृहस्पतिर्ब्रह्मणैव यज्ञकम् सन्दधाति विच्छिन्नै यज्ञकम् सर्वम् दधात् विद्याह सन्दत्यै विश्वे देवादिहमादयम् तामित्याह सन्दत्यैव यज्ञम् देवेभ्यो न दिशति सप्तते अग्ने इत्याह सप्त सप्त वै सप्तथाग्ने प्रियास्तनुभस्ता एवावरुन्धे पुनरो
ऊर्जा सहलय्येत्रमिदः पुरोणा समाहुतेजुः यजमानमेवोर्जा च लय्या च भजतः परिगृह्णात्यादित्या वा अस्मान् लोकादमन्नागमागन्तेमस्मिन् लोके व्यदृश्यन्तरिमम् लोकम् पुनरभ्यवेत्याग्निमाधादेतानि होमानजमवस्थार्थमन्ते सुवर्गम् लोकमानिजः पराजेनम् पुनराजेदाग्निमादधे दशजेतानि होमाञ्जुहुयाद्यामेवादित्यारुध्यमार्ध्वमन्तामेव ध्नोति मम प्रयन्दो अध्वरम् मन्त्रम् बोधेमाग्नजे हरे अस्मै च शृण्वते अस्य प्रत्नामनुद्युतकम् शुक्रम् दुदुह्रे अक्षरः अयसहस्रसामृषिम् अग्निर्मूर्धादिवः कगुत्पतिः पृथिव्या अयम् अपागम् रेतागम् सचिन्वति अयमिह प्रथमोधादिधातृभिरहो दादिष्ठो अध्वरेष्वेद्यः यमो प्रवानो भृगवो विदुरुचुर्वनेषु चित्रम् विभुवम् विशे विशे उभावामिन्द्राग्ने आहुवध्याभारादसः सहमादयुध्यैः उभादातारा विशाकम् रजेडामुभावाजस्य सातजेहुवेव अयम् तेजो निरृत्विजोजतो जातो अलोचथाः तञ्जानन्नग्न आरोहाथा नो वर्धया रजिम् सर्गायोगम् शिववस आसवोर्जमिषञ्चनः भारे बाधस्वदुच्छुनाः अग्ने पवस्वस्वप अस्मै वर्तस्वीर्यम् दधत्पोषकम् रजिम् मजे अग्ने पावकरोचिषा मन्द्रजा देव जिह्वजा आदेवानि वक्षिजक्षि च स नः पावकदे दिवोऽग्ने देवागम् इहावः उपजज्ञकम् हविश्च नः अग्निशुचव्रततमःशुचर्विप्रशुचिः कविः शुचेरोषध आहुतः उदग्ने शुचजस्तव शुक्राभ्राजन्तदीरते तव ज्योतिगुष्यर्चयः आयुर्दा अग्नेस्याजुर्मे देहि वर्चोदा अग्ने शिवर्चो मे देहि तनूपा अग्ने शिल्पम् मे बाह्यग्ने जन्मे तनुवा बोनम् तन्महापृणचित्रावसो स्वस्तिते पारमशीजेन्धानास्वाशतकम् हिमाद्युमन्तः समिधेमहि वयस्वन्दो वयस्कृतम् यशस्वन्दो यशस्कृतकम् सुवीरासो अदाभ्यम् अग्ने सपत्नदम्भनम् वरिषिष्ठे अधिनागे सन्तमग्ने सूर्यस्य वर्चसा कथा स्मृषेणागस्तुतेन संवृजेन धाम्ना त्वमग्ने सूर्यवर्चा असि सम्मामायुषा वर्चसा प्रजया सृजा सम्पश्यामि प्रजा अहमिडप्रजसो मानवेः सर्वा भवन्तु नो गृहे अम्भस्थाम्भो वो भक्षेजमहस्थमहो वो भक्षेजसहस्तसहो वो भक्षेजोर्जस्थोर्जम् वो भक्षेजरेवदेनमध्वमस्मिन् लोकेऽस्मिन् गोष्ठेऽस्मिन् क्षयेऽस्मिन् यो न विहैवस्ते तो भापघात बह्वेर्मे भोजास्तसगम् हिदासि विश्वरूपी रामोर्जा विशाखौपत्येन राजस्पोषेण सहस्रपोषम् वः पुष्या संमयि भो राजस्रजम् उपरत्नाग्ने दिवे दिवे दोषावस्तर्थिजा वयम् नमो भरम् दजेमसि राजन्तमध्वराणाम् गोपामृतस्य दिविम् वर्धमानज्ञस्वेदमे सनत्पिदेव सोनवेग्ने सोपायनो भव सदस्वानस्वस्तदे अग्ने त्वम् नो अन्तमः उदत्राता शिवो भवरोच्यः अन्तासो तिष्ठते दिवः सुम्नाय नूनमेमहे सखिभ्यः वसुरग्निर्वसुश्रवाः अच्छानक्षद्युमत्तमोरयिन्दाः ऊर्जा वः पश्याम्योर्जा मा पश्यत राजस्पोषेण वः पश्यामि राजस्पोषेण मा पश्यते डास्थमसुकृतस्यो नामाविशते रामदः सहस्रपोषम् वः पुष्या संवरि भो राजश्रयन्ता तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धिजाजो नः प्रचोदयात् सोमानग्रस्वर्णम् गृणहि ब्रह्मणस्पते
कक्षेवं दैयौषजम् कदाचनस्तरेरसिनेन्द्रसश्च सिदासुषे उपोपेन्नमखबन्धो यजन्नु ते दानम् देवस्य पृच्छ्यते परित्वाग्ने पुरम् भजम् विप्रगुम् सहस्य धीमहि धृषद्वर्णम् दिवे दिवे भेत्तारम्भम् गुरावदः अग्ने गृहपदे सुगृहपतिरहम् त्वजा गृहपतिना भोजासकम् सुगृहपतिर्मया त्वम् गृहपतिना भोजा शतकम् हि भास्तामाशिषमाशासेतम् तवे ज्योतिष्मतीम् तामाशिषमाशासेमस्मै ज्योतिष्मतीम् अयज्ञो वाजेषजो सामोपप्रयन्तो अभरमित्याहस्तोममेवास्मैजमक्युपेत्याह प्रजा वे पशव उपेवम् लोकम् व्रजामेव पशोमिमम् लोकमुपैहेत्यस्य प्रत्नामनुज्यतमित्याह सुवर्गो वै लोकः प्रत्नः सुवर्गमेव लोककम् समारोहत्यग्निर्मूर्ध्वादिवः ककुदित्याह मूर्ध्वानमेवैनकम् समानानाङ्कलोत्यथो देवलोकादेव मनुष्य लोके प्रतिष्ठद्धजमिह प्रथमोधारिधातृभिरित्याहमेवेनङ्करोद्भावामिन्द्राग्ने आहुवध्यादित्याहौ जो बलमेवावरुन्धेयम् तेजो निरित्विधदित्याह पशवो वैरजिः पशो नैवावरुन्धे षड्भिरुपतिष्ठते षड्वारितवरुदुष्वेवतिष्ठति षड्भिरुत्तराभिरुपतिष्ठते द्वादश सम्पद्यन्ते द्वादशमासाः संवत्सरः संवत्सरदेव प्रतिष्ठति यथा वै पुरुषोऽश्वगोर्जेर्यत्येवमग्निराहितो जेर्यति संवत्सरस्य परस्तादाग्निपावमानेभिरुपतिष्ठते पुनर्नवमे वैनमचरङ्गरोर्दथो पुनात्येवोपतिष्ठते लोकदेवास्यैष उपतिष्ठते यमदेवास्यैष उपतिष्ठते यास्मैवास्यैषोपतिष्ठते यथा पापीयाञ्च आहृत्य नमस्यति धातृगेव तदा दुर्गा अग्ने स्यादुर्मे देहेत्याह दुर्गाख्येषवच्चोदा अग्ने शिवच्चो मे देहेत्याह वच्चोदाख्येषतनोपा अग्ने शिधनुपं मे माहेत्याह तनोपाह्येषो अग्ने जन्मे धनुवा भोनं तन्महावृणेत्याह जन्मे प्रजायेषोनागोनन्दन्महापोरय दिवा मे तदा हचित्रावसो स्वस्तिते पारमशीदेत्याहराद्धैर्वै चित्रावसुरम् जष्ट्यैवादेतस्ये पुराब्राह्मणा अभयसर्वजष्टिमेवावरुन्धरिन्धानास्त्वा शतगुम् हिमादित्याह सदा जुःपुरुषस्येन्द्रिय आजुष्येवेन्द्रिये प्रतिष्ठत्येषा वै सूर्मे कर्णकावत्येतदाह स्म वै देवा असुराणागुम् शततरुहाविस्त्रियुम् हन्धिजदेतदा समिधमातथाभिवज्रमेवे ्रहरतिस्त्रत्या अचम्बट्कारकम् सन्त्वमग्ने सूर्यस्य वर्चसा गथा इत्याहैतत्वमसेदमहम् भोजासमिदाह त्वमग्ने सूर्यवर्चासेत्याहाशिषमेवैतामाशास्ते सम्पश्यामि प्रजा अहमित्याह यावन्तदेव ग्राम्याः पशवस्तानेवावरुन्धेऽम्भस्थाम् भोवो भक्षेदेत्याहाम्भोह्येदामहस्थमहो वो भक्षेदेत्याहमहोह्येदासहस्थसहो वो भक्षेदेत्याह सहोह्येदारोर्जस्थोर्जम् वो भक्षेदेत्याहोर्जोह्येदारेव देनमध्यमित्याह पशवो वै रेवते पशो नैवात्मन्नमयत इहैवस्तेतो वापगातेत्याह ध्रुवा देवैना अनपगाः कुरुत इष्ट कचिद्वा अन्योऽहम्यः कशुचिदन्यः सकम् हिदासि विश्वरूपेरिति वत्समभिमृशत्युपैवैनम् धत्ते कशुचिदमेनम् कुरुते प्रवायेषोऽस्माल्लोकास्यपते य आहवनीयमुपतिष्ठते गार्हपद्यमुपतिष्ठतेऽस्मिन्नेव लोके प्रतिष्ठ तथो गार्हपत्यादैव निन्धते गायत्रेभिरुपतिष्ठते तेजो वै गायत्री तेज देवात्मन् धत्ते सोजते तम् निजमन्वासन्दत्ये गार्हपत्यम् वा मनुद्विपादो वीराः प्रजायन्ते य एव
एवम् विद्वान् देवदाभिर्गार्हवत्यमुपतिष्ठत अस्य वीरोजायतपूर्जावः पश्यान्योर्जामापश्यदेत्याह शतमेवैतामाशास्ते तच्छ पितुर्वरेण्यमित्याह प्रसोत्ये सोमानग्निस्मरणमित्याह सोमपि समेवावरुन्धे गृणहे ब्रह्मणस्पथगित्याह ब्रह्मवर्चसमेवावरुन्धे कदाचनस्तरे रसेत्याह नस्तरे गुम् रात्र्यम् वसति एवम् विद्वानग्निमुपतिष्ठते परित्वान्मे पुरम् भजमित्याह परिथिमे वैदम् परिदधात्यस्कन्धायाग्ने गृहपथगित्याह यथा यजुरेवैतच्छतकम् हिमादित्याह शतम् त्वा हेमुन्तानिन्धिषेदिवा वैददाह पुत्रस्य नाम गृह्णात्यन्नादमे वैनम् करोदिदामाशिषमाशासेतन्दवे ज्योतिष्मदेमिति ब्रोजाद्यस्य पुत्रो जातस्यात्ते तस्मे वास्य ब्रह्मवर्चसे पुत्रो जायते दामाशिषमाशासे मुष्मै ज्योतिष्मदेमिति ब्रोजाद्यस्य पुत्रो जातस्यात्ते तदेवास्मिन् ब्रह्मवर्चसं दधाति अग्निहोत्रम् जुहोति न देव किञ्च यजमानस्य स्पन्दस्यैव तद्रेतस्सिञ्चति प्रजनने प्रजननगुम् हि वा अग्निरथौषधीरम् जगदादहधितास्ततो भोजसे प्रजायम् ते यत्सायम् जुहोतिरेण देव तत्सिञ्चति प्रैव प्रातस्तनेन जनयति तद्रेतस्सिक्तम् न त्वष्ट्राविकृतम् प्रजायते यावच्छो वैरेतसः सिक्तस्य त्वष्टारूपाणि विकरोति तावच्छो वै तत्प्रजायत एष वैदैव्यस्पष्टायोजतेतसदेव सिद्धस्य बहुशो रूपाणि विकरोति सप्रैव जायते श्वश्वो भूयान् भवति च एवम् विद्वानग्निमुपतिष्ठते हर्देवानामासेद्रात्रिरसुराणाम् ते सुरायद्देवानाम् युक्तम् वेद्यमासेत्तेन सह रात्रिम् प्राविशन्ते देवाहीनान्यन्दते पशवहिममेवाग्निर्गस्तवावसनस्तुतः पशोन् पुनर्गास्वदेतिमस्तु भेभ्यस्तुतो रात्र्या अध्यहरभि पशोन्निराजत्ते देवाः पशोन् वित्त्वा कामागुम् अकुर्वत य एवम् विद्वानग्निमुपतिष्ठते सुमान् भवत्यादित्यो वा अस्माल्लोकादमल्लोकमये सोमल्लोकम् गत्वा पुनरिमल्लोकमभ्यध्यायत्सलिमल्लोकमागत्य मृत्योरविभे मृत्युसंयुतनिभ्ययम् लोकः सोमन्यते मुनेवाग्निग्रस्तवानि समास्तुतः सुभर्गम् लोकम् गमयिष्यति सोऽग्निमस्तौ सदेनग्रस्तुतः सुभर्गम् लोकमगमयद्यदेवम् विद्वानग्निमुपतिष्ठते सुभर्गमेव लोकमेति सर्ववाजुरेत्यभिवावेशो आरोहदिगजेनापतिष्ठते यथा खलु वै श्रेयानभ्यारोढः कामयते तथा करो दिनक्रमुपतिष्ठते न प्रादस्सगम् हिनक्तम् कृतानि सृज्यन्ते सह श्रेयागिश्च पापीजागिश्च साधे ज्योतिर्वा अग्निस्तमोरात्रिर्यन्नक्तमुपतिष्ठते ज्योतिषैव तमस्तरत्युपस्थेयोग्ने दिशयन्वैतमुपार्च्छत्यथको देवानहरहर्याचिष्यते तस्मान्नोपस्थेयोऽथो खल्बाहुराशिषे वैकैकजमानो यजदगित्येषा खलु वा आहिताग्नेराशेर्यदग्निमुपतिष्ठते तस्मादुपस्थेयः प्रजापतिः पशो न सृजतते सृष्टा अहोरात्रे सन्तान् छन्दोभिरन्वविन्दद्यच्छन्दोभिरुपतिष्ठते स्वमेव तदन्विच्छति न तत्र ्यस्तेत्याहृजो हरहर्पतिष्ठतो वा अग्न्यम् प्रत्यङ्मुपतिष्ठते प्रत्ययनमोषधि यः परामिष्पम् प्रजया पशुभिरेधिकमादल्यङ्गोपतिष्ठे धनैनम् प्रत्योषधि न विष्पम् प्रजया पशुभिरेति मम नाम प्रथमम् जातवेदः पिता माता च दधतुर्यदग्रे त्वम् विभ्रे पुनरामदयितोस्तवाहम् नाम विभराण्यग्ने मम नाम तव च जातवेदो भाससीतिव विवसानौ ये च रामः
आयुषे त्वम् जीवसे भजन् यथा यथम् व्यपरिदधावहै पुनस्ते नमाग्नदे प्रतिविद्धाय नमो नाधृष्टाय नमः सम्राजे षाढो अन्यबृहद्वजा विश्वजित्सहन्त्यश्रेष्ठो गन्धर्वः स्वप्यदानो अग्नदेवास्त्वामाहुतदस्त्वद्विवाचनाः सम्मामायुषा सङ्गौ पत्येन सुहिते माधाः अयमग्निश्रेष्ठतमोऽयम् भगवत्तमोजगम् सहस्रसातमः अस्मा अस्तु सुवीर्यम् मनोज्योतिर्जुषदामाज्यम् विच्छिन्न यज्ञकंसमिमम् दधातु या इष्टा पशुसो निमृतश्च ताः सन्दधामि हविषा घृतेन पयस्वते रोषधजः पयस्वद्भिरुधाम् पयः अवाम् पयसो यत्पयस्ते नमामिन्द्रसगुं सृज अग्ने व्रतपदे व्रतम् चरिष्यामि दच्छकेयम् तन्मे राध्यताम् अग्निगुम् होतारमिहतगुम् हुवे देवानयज्ञयानि हयानि हवामहे आयम् तु देवाः सुमनस्य मानाभियम् तु देवाः विशो मे अस्य कस्माजनक्तु सत्त्वाजनक्तु यानि घर्मे कपालान्यपचिन्वन्ति मेधसः ओष्णस्तान्यविव्रतयन्द्रवायो विमुञ्चताम् अभिन्नो घर्मो जेरदा निर्यतस्तदघन् पुनः युद्धो वेदिः परिसयश्च सर्वे यज्ञस्यादुरनुसञ्चरन्ति त्रयस्त्रिगम् सप्तन्तभोजेऽपि तद्निरेतदिमै यज्ञज्ञस्वधजा ददन्ते तेषाम् छिन्नम् व्रत्ये तद्दधामि स्वाहा घर्मो देवागुम् अप्येतु वैश्वा नरो न भूत्या प्रजातु परावतः अग्निरुक्षेन वाहसा ऋतावानम् वैश्वानरमृतस्य ज्योतिषस्पतिम् अजस्रम् घर्ममेमहे वैश्वानरस्य धगुंसनाभ्यो बृहदरिणारेकस्वमस्य या कविः उभापितरामहयन्न जायताग्निर्द्या वा पृथिवे भूरिरेतसा पृष्टो दिवि पृष्टो अग्निः पृथिव्याम् पृष्टो विश्वापोषधीराविवेश वैश्वानरः सहसा पृष्टो अग्निः स नो निवासरिडः पादुनक्तम् जातो यदग्ने भुवनाव्यक्षः पशुन्न गोपायर्यः परिज्मा वैश्वानरब्रह्मणे विन्दगातुम् योऽयम् पादः स्वस्तिभिः सदा नः त्वमग्ने शोचिशासोऽसु चान आरोदसी अवृणा जायमानः त्वम् देवागम् अभिशस्तेन मुञ्चो वैश्वानरजातवेदो महित्वा अस्माकमग्ने मघवत्सुधारजानामि क्षत्रमजलगुम् सुवीर्यम् वयम् जयम शिनकुम् सहस्रणम् वैश्वानरवाजमग्ने तभोदिभिः वैश्वानरस्य सुमतोऽस्यामराजाहिकम् भुवनानामभिश्रेः यो जातो विश्वमिदम् विचष्टे वैश्वानरो यतते सूर्येण अवदेहेणो वरुणनमोऽभिरवयज्ञेभिरेमहे हविद्भिः क्षयन्नस्मभ्यमसुरप्रचेतो राजन्येनागुंसिशिश्रथः कृतानि उदुत्तमम् वरुणवासमस्मदवासमम् विमध्यमग्निश्रथाय तथा वयमादित्यव्रते तवानागसो अलितदे स्याम दधिग्रावृण्णो अकारिषम् जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरतृण आयोगुंसितारिषत् आदधिग्राश्यवसा पञ्चकृष्टे सोऽजलिवज्योतिषापस्ततान सहस्रसाश्यदसा वाज्यर्वा वृणक्तुमद्भासमिमावचागुंसि अग्निर्मोर्ध्वा भुवः मरुतो यद्धवो दिवः सुम्नायन्तो हवामहे आदो न उपगन्तन यावश्शर्म शमानाय सन्ति त्रिधातो निदासुषेरच्छताधि अस्मभ्यम् तानि मरुतो वियन्तरयन्नो धत्तवृषणः सुवीरम् अदितिर्न पुरुष्यत्वदिति शर्म यच्छतु अदितिः पात्मगुम्हसः महीमोषु पातरगुम् सुव्रतानामृतस्य पत्नीमवसेहुवेम त्रिविक्षत्रामचरन्ते मरोचेगुम् सुशर्माणमदितिगुम् सुप्रणीतिम् सुत्रामाणम् ऋषवेन्द्यामनेहसगुम् सुशर्माणमदितिगुम् सुप्रणीतिम्
दैवेन्नावज्ञस्वरित्रामनागसमस्रमन्ति मारुहे मा स्वस्तये इमागं सुलाभमारुहगं सदारित्रागं सदस्थ्याम् अच्छिद्राम् पारजिष्णुम् ॐ सन्त्वासम् च विगजुषा प्रजामायुद्धनम् च बृहस्पतिप्रसूतो विदमान इहमानिषत् आर्जमसि सत्यमसि सत्यस्याध्यक्षमसि हविरसि वैश्वानरम् वैश्वदेवमुद्बोधसुष्मगम् सत्यौजाः सहसि सहमानमसि सहस्वारादे सहस्वारादे जनः सहस्वमृदनाः सहस्वमृदन्यतः सहस्रमेरुजमसि तन्मा जिन्वाज्यस्याज्यमसि सत्यस्य सत्यमसि सत्यायुरसि सत्यसुष्मसि सत्येन त्वाभिकारयामितस्य ते भक्षेर पञ्चानाम् त्वावादानाय यन्त्राय धत्राय गृह्णामि पञ्चानाम् त्वत्तूनाय यन्त्राय धत्राय गृह्णामि पञ्चानाम् त्वादिशाय यन्त्राय धत्राय गृह्णामि पञ्चानाम् त्वा पञ्चजनानाय यन्त्राय धत्राय गृह्णामि चलोऽस्त्वा पञ्चबिलस्य यन्त्राय धत्राय गृह्णामि ब्रह्मणस्त्वा तेजसे यन्त्राय धत्राय गृह्णामि क्षत्रस्य त्वौजसे यन्त्राय धत्राय गृह्णामि विषयत्वा यन्त्राय धत्राय गृह्णामि सुवीर्यायत्वा गृह्णामि सुप्रजास्त्वा गत्वा गृह्णामि राजस्पोषादत्वा गृह्णामि ब्रह्मवर्चसादत्वा गृह्णामि भोरस्माकगं हविर्देवानामाशिषो यजमानस्य देवानान्त्वा देवताभ्यो गृह्णामि कामादत्वा गृह्णामि ध्रुवासध्रुवाहकंस जातेषु भोजा सन्धेरश्चेत्तापसविदुग्रोहस्युग्रोहकंस जातेषु भोजा समुग्रश्चेत्तापसविदभिभोरस्य विभोरहन्त जातेषु भोजा समभिभोश्चेत्तापसविद्युनज्मित्वा ब्रह्मणा दैव्येन हर्जायास्मै वोढवे जातवेदः इन्धानास्त्वा सुप्रजसः सुवेदाज्योर्जीवेम परिहृतो भजन्ते यन्मे अग्ने अस्य यज्ञस्य ऋष्याद्यद्वा स्कन्धाराज्यस्योत विष्णो तेन हन्मि सपत्नम् दुर्मराजुमैनम् दधामि निर्वृत्या उपस्थे भोर्भुवः सुवरुत्सुष्मो अग्ने यजमानादेजनसुष्मो अभिदासते अग्ने देवेद्धमन्विद्धमन्त्रजिह्वामर्त्यस्य देहो धर्मोर्ध्वन्नादिघर्मिराजस्पोषाजरुद्रराज सुवीर्याजमनोऽसि प्राजापत्यम् मनसा मा भूतेनापि सवागस्यैन्द्रे सपत्नक्षयणे वाचा मेन्द्रियेणापि शमसन्तमृतोनाम् प्रीणामि समाः प्रेतः प्रीणातु ग्रेष्ममृतोनाम् प्रीणामि समाः प्रेतः प्रीणातु परिषादतो प्रेणामि धामाः प्रेताः प्रेणम् शरदमृतोनाम् प्रेणामि सामाः प्रेताः प्रेणादु हेमन्तशिशिरामृतोणाम् प्रेणामि कौमाः प्रेतौ प्रेणेतामग्ने सोमयोरहम् देवयज्यजाचक्षुष्माम् भोजातमग्नेरहम् देवयज्यजान्नादो भोजा सन्दब्धिरस्य दब्धो भोजातममन्दभेदमग्ने सोमयोरहम् देवयज्यजा वृत्रः भोजासमिन्द्राग्निजोरहम् देवयज्यदेहेन्द्रियाव्यन्नादो भोजासमिन्द्रस्याहम् देवयज्यदेहेन्द्रियावे भोजासम् महेन्द्रस्याहम् देवयज्यजा जयमानम् महिमानङ्गमेदमग्ने स्पृष्टकृतोऽहम् देवयज्यजा दुष्मान् यज्ञेन प्रतिष्ठाङ्गमेदम् अग्निर्मादुरिष्टात्पादु सविता घशकम् साद्यो मेन्दि दूरेरादीयधितमेतेन चेषकम् सुलोपवर्षवर्मजे हेमान् भद्राम् दुर्यागुम् अभ्येहि मामनुव्रधान्यो शीर्षाणि मृढमिडजे ह्यदितजे हि सरस्वत्ये हिरन्दिरसि रमदिरदि सोनर्यसि दुष्टे दुष्टिम् देशीजो महोद उपहवन्ते शीदशामे सत्याशीरस्य यज्ञस्य भोजादरेण तामन यज्ञोदिमगुरोहदिवम् गच्छति जो देवजानः पन्थास्तेन यज्ञो देवागुङ्गप्ये त्वस्मास्मिन्द्रगिम्
इन्द्रियम् दधात्वस्मान् राज उदधिज्ञाः सचन्दामस्मासु सोमाशिहस्सानः प्रजा सुप्रतोर्धर्मघोणे दुष्टिरसि जुषस्व नो दुष्टानोऽसि दुष्टिम् जेगमेजम् मनोज्योतिर्जुषतामाज्यम् यच्छन्नै यज्ञगोसमिमम् दधातु बृहस्पतिस्तनुतामिमन्नो विश्वे देवादिहवादयन्ता ब्रह्मबिम्बस्पदतो मे माक्षादिगुर्वतो मे मोबलसत्प्रजापतेर्भागोः स्योर्जस्मान् पयस्मान् प्राणापानौ मे पाहि समानौ ध्यानौ मे पाह्युदानौ ध्यानौ मे पाह्यक्षितोऽस्ति क्षित्ये मा मे श्रेष्ठा अमुद्रामुष्मिन् लोके बर्हिषोऽहम् देव गज्जयाः प्रजामान् भोजा सन्दरासगुंसस्याहम् देव गज्जया पशुमान् भोजा समग्ने स्पष्टकृतोऽहम् देव गज्जया युष्मान् यज्ञेन प्रतिष्ठाङ्गमेन भग्नेरहमुज्जिति मनोज्जेषगुंसोमस्याहमुज्जिति मनोज्जेषमग्नेरहमुज्जिति मनोज्जेषमग्ने सोमजोरहमुज्जिति मनोज्जेषमिन्द्राग्निजोरहमुज्जिति मनोज्जेष इन्द्रस्याहमुज्जति मनोज्जेषम् महेन्द्रस्याहमुज्जति मनोज्जेषमग्ने स्पष्टकृतोऽहमुज्जति मनोज्जेषम् राजस्य मा प्रसवेणोः ग्राभेणो न गृभीत् अथा सलग्नागुम् इन्द्रो मे निग्राभेणाधरागुम् अगः ग्राभम् च निग्राभम् च ब्रह्मदेवा अवेवृधन् अथा सपत्नामिन्द्राग्ने मे विशोचेनाण्यस्यताम् ये मा अग्मन्नाशुशोदोहकामा इन्द्रवन्तो वनामहे सुक्षेमहि प्रजामिषम् रोहितेन त्वाग्निर्देवताङ्गमयतु हरिभ्याम् त्वेन्द्रो देवताङ्गमयत्वेदसेन त्वा सूर्यो देवताङ्गमयतु विजयमुञ्चामि रसनाभिरश्मेन विजोत्राणि परिसर्तनानि धत्ता तस्मा सुद्रविणै यच्च भद्रम् वृणो ब्रूताद्भ्याम् देवतासु विष्णोः शय्योरहम् देव यज्जया यज्ञेन प्रतिष्ठाङ्गमे जगुम् सोमस्याहम् देव यज्जया सुरेतारेतोऽधिषेयत्वष्टुरहम् देव यज्जया पशूनागुम् रूपम् कुशेयम् देवानाम् पत्नीरग्निर्गृहपदर्यज्ञस्य मिथुनम् तजोरहम् देव यज्जया मिथुनेन प्रभूदासम् वेदोऽसि वित्तिरसि विजय कर्मासि करुणमसि क्रियासकम् सलिलसि सनितासि सनेन घृतवन्तम् ङ्गुराजिनगम् राजस्पोटकम् सहस्रिणम् वेदो ददातु वाजिनम् आप्यायताम् ध्रुवाधितेन यज्ञैर्यज्ञम् प्रतिदेव यद्भ्यः सूर्यादावोधो दित्या उपस्थ उदुधारा पृथिवे यज्ञे अस्मिन् प्रजापतेर्विभान्नाम लोकस्तस्मिज्ञस्वादधामि सह यजमानेन सदसि सन्मे भोजाः सर्वमसि सर्वम् मे भोजाः पूर्णमसि पूर्णम् मे भोजा अक्षतमसि मामे क्षेष्ठाः प्रात्स्यान् दिशि देवानित्विचो मार्जयन्ताम् दक्षिणादान् दिशि मासाः पितरो मार्जयन्ताम् प्रदेच्याहान् दिशि गृहाः पशवो मार्जयन्ताम् ोषधजो वनस्पतजो मार्जयन्ता भोर्ध्वायान् दृशिलग्नः संवत्सरो यज्ञपजर्मार्जयन्ताम् ग्रष्माक्रमाः सभिमादिहाकारत्रेण सन्दसा पृथिवे मनुविक्रमे निर्भक्तः स्वयम् ग्रष्मा विष्णाक्रमाः सभिषस्तिहाद्रष्टुभेन सन्दसान्तरिक्षमनुविक्रमे निर्भक्तः स्वयम् ग्रष्मा विष्णाक्रमाः स्वराजे हन्ता जागतेन छन्दसादिपमनुविक्रमे निर्भक्तः स्वयम् ग्रष्माक्रमाच शत्रो यतो हन्ता नट्टुभेन छन्दसादिशोऽनुविक्रमे निर्भक्तः स्वयम् ग्रष्मः अगन्मसुभस्वरगन्मसन्दृशस्ते मा छत्सिगत्ते तपस्तस्मै ते मा वृक्षसुभोरसि श्रेष्ठो रश्मीना मा दुर्धा अस्याजुम्मे धेहि वर्चोघा असि वर्चो मयिधेहेदमहममुम् धादुर्यमाभ्यो दिग्योऽस्ति दिवोऽस्मादन्तरिक्षादस्ते पृथिव्या अस्मादन्नाद्या निर्भजामि निर्भक्तः सगन् ग्रष्मः सञ्चोदिषा भोपमेन्द्रे मावृतमन्वावर्ते समहं वदजा संवजाः
प्रजासमहगो राजस्पोषणसंमया राजस्पोषस्समिद्धो अग्ने मे देदिहितमे ध्याते अग्ने देव्या संवसुमान यज्ञोपसेजाम् भोजासमग्नायोगं शिववसा सुवोर्ध्वमिषञ्चनः हारे बाधस्मदुच्छुना अग्ने भवस्वस्तव अस्मे वर्चस्वीर्यम् दध पोषकं रजं वदे अग्ने गृहपदे सुगृहपतिरहं त्वया गृहपतिना भोजासगं सुगृहपतिर्मया त्वं गृहपतिना भोजाशतकं हिमास्तामासु शमाशासे तं तवे ज्योतिष्मदीं त्वामासु शमाशासे पुष्मे ज्योतिष्मदीं कस्त्वायुनग्नि सत्त्वा विमुञ्चत्वग्ने व्रतपदे व्रतमचारिषं तदशकं तन्मे राधिजज्ञो बभूवस आबभूवस प्रजज्ञे समावृधे स देवानामधिपतिर्बभूवसो अस्माकम् अधिपतिम् करोजोभिर्यस्यामपदजोरजेनाम् गोमागुम् अग्नेऽभिमागुम् अश्वे यज्ञो नृवत्सखासदमिद प्रमृश्यः इडावागुम् देशो असुरप्रजावान् दीर्घो नदिः प्रसुबुद्धः स्वभावान् यथा वै समृतसोमा देवं वाजेते समृतयज्ञागद्वर्षपूर्णमासौ कस्य वाह देवायज्ञमागच्छन्ति कस्य वा न बहूनाय यजमानानायो वै देवताः पूर्वः परिगृह्णाति स जनाश्वो भूते गजत जेतं वै देवानामायतनैयदाहवनीयोऽन्तराग्ने पशूनाङ्गारिह पत्यो मनुष्याणाम् ह्वाहार्यपजनः पितृणामग्निम् गृह्णाति स्वदेवायतने देवताः परिगृह्णादिताश्वो भूते यजते व्रतेण मेध्योऽग्निर्व्रतपदम् ब्राह्मणो व्रतभृद्व्रतमुपैष्यम् ब्रूजादग्नेः व्रतपते व्रतम् चरिष्यामि अग्निर्वै देवानाम् व्रतपतिस्तस्मादेव प्रतिप्रोच्य व्रतमालभते बलिहिषा पूर्णमासे व्रतमुपैति वत्सैरमावास्यायामेतध्येतजो राजतनमुपस्थेर्यः पूर्वश्चाग्निरपरश्चेत्याहुर्मनुष्या इन्वा उपस्थेर्नमिच्छन्ति किमु देवा एषान्नवावसानमुपास्मिंश्वो यक्ष्यमाणे देवता वसन्ति यदेवं विद्वानग्निमुपस्तृणादि यजमाने न ग्राम्याश्च पशवो वलुध्या आरण्याश्चेत्याहु यद्ग्राम्यानुपवसति तेन ग्राम्यानवरुन्धे यदारण्यस्याश्नाति तेनारण्यान् यजनाः स्वानुपवसे कृते भक्त्यस्यादारण्यस्याश्नातीन्द्रियम् वा आरण्यमिन्द्रियमेवात्मन्धत्ते यजनाः स्वानुपवसे क्षोधकस्याद्यदश्नीयाद्रुद्रोऽस्य पशोरभिमन्येतापोऽश्नाति तन्नेवाशितम् नैवानसि तन्नक्षोभुगो भवति नास्य रुद्रः पशोनभिमन्यते वज्रो वै यज्ञः क्षुत् खलु वै मनुष्यस्य भ्रातुर्यो यदनाश्वानुपवसति वज्रेणैव साक्षात् क्षुतम् भ्रातुर्यगम् हन्ति यो वै श्रद्धामनारभ्य यज्ञेन गजतेनास्येष्टादश श्रद्धते प्रणयति श्रद्धावावश्रद्धामेवारभ्य यज्ञेन गजत उभये स देव मनुष्यादिष्टाय श्रद्धते तदाहुरधिवादेतामत्रन्नेदं दिवाचं मनो वा वैतानातिनेदं देदि मनसा प्रणयतेयं वै मनो न यै प्रणयत्यस्कन्दः विर्भवति जदेवं वेदयज्ञायुधानि सम्भरति यज्ञो वै यज्ञायुधानि यज्ञमेव तत्सम्भरति एकमेकगम् सम्भरे पितृदे भक्त्यानि सृजत्सह सर्वाणि मानुषाणि द्वे द्वे सम्भरति राज्यानुवाक्यो देवरूपम् करोत्यथो मिथुनमेव यो वेदश यज्ञायुधानि वेदमुखतो यज्ञः कल्पते श्च कपालानि चाग्निहोत्र हवणे दशोर्पञ्च कृष्णा जलञ्च
संज्ञाचोरुखलम् च मुसलम् च दृढच्चोपलाचेतानि वेदस यज्ञायुधा निज देवम् वेदमुखतोऽस्य यज्ञः कल्पते यो वै देवेभ्यः प्रतिप्राच्यज्ञेन यजते जुषम् देहस्य देवाहव्यगम् हविर्निरुप्यमाणमभिमन्दलेताग्निगुम् होदानमिहतगुम् हुपदिति देवेभ्य देव प्रतिप्राच्यज्ञेन गजते जुषम् देहस्य देवाहव्यमेष वै यज्ञस्य गृहो गृहे त्वैव यज्ञेन गजते तदु जित्वा वाचम् यच्छति यज्ञस्य सत्या अथो मनसा वै प्रजापतिर्यज्ञमतनुतमनसैव तद्यज्ञम् तनुते रक्षसा मनन्वचाराजयो वै यज्ञम् योगागते जुनग्विजुङ्क्ते युञ्जाने शुकस्त्वा जुनग्वि सत्त्वा जुनग्विद्याः प्रजापतिर्वैकः प्रजापतिनैवैनैर्जुनग्विजुङ्क्ते युञ्जाने शु प्रजापतिर्यज्ञान सजताग्निहोत्रम् चाग्निष्टोमम् च पौर्णमासेञ्चोक्षम् चामावास्याञ्चातिरात्रम् च तामृतमिमे तावदग्निहोत्रमासे तावानग्निष्टोमो यावते पौर्णमासे तावानुक्षो यावत्यमावास्या तावानतिरात्रो यदेवम् विद्वानग्निहोत्रम् जुहोति यावदग्निष्टोमेनोपाप्नोति तावदुपाप्नो ेवम् विद्वान् पौर्णमासे गजते नावदुक्षेणोपाप्नोति तावदुपाप्नोति गदेवम् विद्वानमावास्याजते नावदति रात्रेणोपाप्नोति तावदुपाप्नोति परमेक्षिणो वाजेषज्ञोग्रासेर्तेन स परमाङ्गाष्ठामगच्छत्तेन प्रजापतिम् निरवासाय गत्तेन प्रजापतिः परमाङ्गाष्ठामगच्छत्तेन ेन्द्रम् निरवासाय जप्तेनेन्द्रः परमाङ्गाष्ठामगच्छत्तेनाग्नेशोमौ निरवासाय जप्तेनाग्नेशोमौ परमाङ्गाष्ठामगच्छतानि यदेवम् विद्वान् दर्शपूर्णमासौ यजते परमामेव काष्ठाङ्गच्छति यो वै प्रजातेन यज्ञेन निजते प्रजया पशुभिर्विशमेर्जायते द्वादशमासाः संवत्सरो द्वादश द्वन्द्वानि दर्शपूर्णमासजोस्तानि सम्पाद्यानीत्याहुर्वत्सम् चोपावसयत्युखाम् चाधिश्रयत्यवचहन्ति दृषतौ च समाहन्त्यधि च पपते कपालानि चोपदधाति पुरोडासम् चाधिश्रयत्याज्यम् च स्तम्भयजश्च हरत्यभि च गृह्णाति वेदिम् च परिगृह्णाति पत्नीञ्च सन्नह्यति प्राक्षणीश्चासादयत्याज्यम् चैतानि वै द्वादश द्वन्द्वानि दर्शपूर्णमासजो स्तानि च देवगुम् सम्पाद्य गजते प्रजातेनैव यज्ञेन गजते प्रजजा पशुभिर्मिथुनैर्जायते ध्रुवोऽसि ध्रुवोऽहगुम् स जाते च भोजा समिद्याः ध्रुवानेवैनाम् कुरुत उग्रो स्युग्राहगुम् स जाते च भोजा समिद्याः प्रतिपादन एवैनाम् कुरुते विभोरस्य विभोरहगुम् स जाते च भोजा समिद्याः जलेवैनम् प्रत्युत्पिपेते तमुपास्तते दुनज्मित्वा ब्रह्मणादैर्येनेत्याहैषवा अग्नेर्योगस्तेनैवैनैनक्तिलज्ञस्य वै समृद्धेन देवाः स्वर्गम् लोकमायन यज्ञस्य व्यर्थेनासुरान् पराभावजनजन्मे अग्ने अस्य यज्ञस्य निष्यादित्याह यज्ञस्यैव समृद्धेन यजमानः स्वर्गम् लोकमेति यज्ञस्य व्यर्थेनभ्यातृजान् पराभावयत्रग्निहोत्रमेताभिर्व्याहृतेभिरुपसादने यज्ञमुखम् वा अग्निहोत्रम् ब्रह्मैताव्याहृतयो यज्ञमुखदेव ब्रह्मकुरुते संवत्सरे जागतमेताभिरेवोपहादये ब्रह्मणैवोभयतः संवत्सरम् परिगृह्णाति दर्शपोर्णमासौ जातम् मास्यान्यालभमानदेताभिर्व्याहृतेभिर्हवेगिश्यासादये यज्ञमुखम् वै दर्शपोर्णमासौ जातम् मास्यानि ब्रह्मैताव्याहृतजो यज्ञमुखदेव ब्रह्मगुरुदे संवत्सरे परिजागतनेताभिरेवासादये ब्रह्मणैवोभयतः संवत्सरम् परिगृह्णाति यद्वै यज्ञस्य साम्ना क्रियते राष्ट्रम् यज्ञस्याशेर्गच्छति यदि चापि संयज्ञस्याशेर्गच्छ
यच्छत्तथम् ब्राह्मणो नाशीर्केण यज्ञेन विदते सामिथे नीरनुवक्ष्यन्नेताव्जाहृतेः पुरस्ताद्दद्धा ब्रह्मैव प्रतिपदम् कुरुते तथा ब्राह्मणः साशीर्केण यज्ञेन गजते गङ्गामजे जगजमानम् भ्रातृभुजमश्च यज्ञस्याशीर्गच्छेति जितश्चैताव्जाहृतेः पुरोनुवाक्यायाम् दद्धा भ्रातृव्यदे भक्त्या वै पुरोनुवाक्या भ्रातृभुजमेवास्य यज्ञस्याशेर्गच्छति जान् कामजे गजमानान् समावत्येनान् यज्ञस्याशेर्गच्छेति जितेषामेताम् जाहृतेः पुरोनुवाक्यायाद्भर्तदेकान् दद्ध्याद्याज्यादे पुरस्तादेकाद्याज्यादर्भर्तदेकान् तथैनान् समावते यज्ञस्याशेर्गच्छति यथा मे पर्जन्नः सुवृष्टम् वर्षद्येवम् यज्ञो गजमानाय वर्षति स्थलजोदकम् परिगृह्णम् जाषिषा यज्ञम् यजमानः परिगृह्णाति मनोऽसि प्राजापत्यम् मनसा मा भूतेन विषेत्याह मनो वै प्राजापत्यम् प्राजापत्यो यज्ञो मनजेव यज्ञमात्मम् धत्ते वागस्येन्द्रियसमध्यक्षगणे वाचा मेन्द्रियेण विषेत्याहैन्द्रिये वै वाग्वाचमेवैन्द्रियमात्मम् धत्ते यो वै सप्तदशम् प्रजापतिम् यज्ञमन्वाजप्तम् वेद प्रतियज्ञेन तिष्ठति न यज्ञाद्भगम् शत आश्रामयेति चतुरक्षरमस्तु श्रौषयति चतुरक्षरम् यजेति द्व्यक्षरम् ये यजामहरिति पञ्चाक्षरम् द्व्यक्षरोपषट्कार देश वै सप्तदशः प्रजापतिर्यज्ञमन्वाजत्तो यदेवम् वेद प्रतियज्ञेन तिष्ठति न यज्ञाद्भगम् स तेजो वै यज्ञस्य प्रागणम् प्रतिष्ठामुदजनम् वेद प्रतिष्ठ ष्ठेन यज्ञेन सज्ञस्थाङ्गच्छत्याश्रामयास्तु श्रौषभ्यतजे यजामहेव षट्कारयेदम् वै यज्ञस्य प्रायणमेषा प्रतिष्ठैतदुदयनञ्जदेवम् वेद प्रतिष्ठतेनारिष्टेन यज्ञेन सज्ञस्थाङ्गच्छति यो वै सोऽनृतादीदोऽहम् वेद दुहजे वै नाञ्जज्ञो वै सोऽनृताश्रावजे ऐ वै नामः पदस्तु श्रौषणित्युपावास्राज्यजेत्युदन ैषेद्येनजामहरित्युपासदत्मषट्कारेण दोग्ध्येष वै सोऽनृता देदोहो यजेमम् वेद दुहजे वैनाम् देवा वै सत्रमासदतेषाम् दिशो दस्यन्तजेतामार्द्राम् पङ्क्तिमपश्यन्नाश्रावजेति पुरोवातमजनजन्नस्तु श्रौषणित्यभ्रगम् समप्रापजनयजेति विद्युतमजनजनजेनजामहजति प्रापरिषजन्नभ्यस्तनजन्मषट्कारेण ततो वैते प्राव्यागम् जलदेवम् वेद प्रास्मे दिशव्यागम् दे प्रजापतिम् त्वो वेद प्रजापतिस्त्वम् वेदजम् प्रजापतिर्वेद स पुण्या भवत्येष वै छन्दस्य प्रजापतिराश्रामयास्तु श्रौषड्यजजे यजामहे षट्कारो यजेवम् वेद पुण्यो भवति वसन्तमृतूनाम् प्रीणामेत्याहर्तवो वै प्रजाचारितोनेव प्रीणादिते स्मये प्रीता यथा पूर्वम् कल्पन्ते कल्पम् ते स्मारितवो यजेवम् वेदाग्नेशोमजोरहम् देव यज्जरा चक्षुष्माम् भोजा समित्याहाग्नेशोमाभ्याम् वै यज्ञश्चक्षुष्मान्ताभ्यामेव चक्षुरात्मम् धत्तेऽग्नेरहम् देव यज्जरान्नादो भोजा समित्याहाग्निर्वै देवानामन्नादस्तेनैवान्नाद्यमात्मम् धत्ते दभ्यजस्य दब्धो भोजा समुन्दभेजमित्याहैतया वेदभ्या देवा असुरान दभ्रुवन्त देवभ्रातुर्मिलन्दभ्राद्यग्नेशोमजोरहम् देव यज्जजा वित्रहा भोजा समित्याहाग्नेशोमाभ्याम् वायुन्द्रो वित्रमहन्ताभ्यामेव भ्रातुर्यज्ञस्तृणद इन्द्राग्नजोरहम् देव यज्जजेन्द्रियाव्यन्नादो भोजा समित्याहेन्द्रियाव्येवान्नादो भवतेन्द्रस्याहम् देव यज्जयेन्द्रिया वे भोजा समित्याहेन्द्रियाव्येव भवति महेन्द्रस्याहम् देव यज्जया महिमानम् गमे जमित्याह जयमानमेव महिमानम् गच्छ प्रज्ञे स्पृष्टकृतोऽहम् देव यज्जया दुष्मान् यज्ञेन प्रतिष्ठाम् गमे जमित्याहादुरेवात्मम् धत्ते प्रतियज्ञेन तिष्ठति इन्द्रम् वो विश्वदस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः
इन्द्रम् नरो नेमधिताः वन्दे यत्पार्याजुनजतेधियस्ताः शूरो निषादा समसश्चकान आगोमतिव्रजभजात्पन्नः इन्द्रियाणि शतक्रतो जाते जनेषु पञ्चसु इन्द्रतानि दहावृणे अनुदेदाय महगिन्द्रियाय सत्रापे विश्वमनुभृद्रहत्ये अनुक्षत्रमनसः जत्रेन्द्रदेवेभिरनुते नृषह्ये आयस्मिन् सप्तवासवास्तिष्ठन्ति स्वारुहो रथा विषर्हदीर्घश्रुत्तमलिन्द्रस्य घर्मो अतिथिः आमासपक्वमैरलासोरुदगं रोहयो दिवि धर्मन्न सामन्तपदासु भृक्तिभिर्जुष्टम् गर्वणसे गिरः इन्द्रमिद्गाथिनो बृहदिन्द्रमर्गेभिरर्किणः इन्द्रम् वाणीरनौषधा गायम् दित्वा गायत्रिणोऽर्चन्तर्कमर्किणः ब्रह्माणस्वाशतक्रतवद्वविंशनिगजेमिरे अगुम्होमुचे प्रभरे वामनेषामोषिष्ठता उन्ने सुमतिम् गृणानाः इदमिन्द्रप्रतिह विजङ्गृभागसत्याः सन्तुजमानस्य कामाः विवेशजन्माधिषणादिजानस्तवै पुरापार्याजिन्द्रमह्नः अगृह्मसौजत्र पेपरद्यथानो नावेभजान्तमुभजे हवन्ते प्रसम्राजम् रथममध्वराणामगम् होमुचम् रटभै यज्ञजानाम् अपान्नवारमश्विना हयन्तमस्मिन्नरयम् हृजम् धत्तमोजः विनयन्द्रमृधो जयनीचायच्छपृतम् यतः अधस्पदन्तमेङ्कृथिजो अस्माकम् अभिदासते इन्द्रक्षत्रमभिवाममोजो जायथा विषभजर्षणीनाम् अपानुजोजनममित्रयम् दपुरम् देवेभ्यो अगृणोरुलोकम् मृगोऽनुभेमः कुशलो गिरिष्ठाः परापदाजगामावरस्याः सृजगुम् सगुम् शाजपविमिन्द्रदिग्मम् विशत्रोऽन्ताढिविमृधोऽनुदस्व विशत्रोऽनुविमृधोऽनुदविरुद्रस्य हनोरुज विमन्युनिन्द्रभामितो मित्रस्याभिदासदः दादा रमिन्द्रमविता रमिन्द्रगुम् हवे हवे सुभगुंशो रमिन्द्रम् वेन शक्रम् वरुहो रविन्द्रज्ञस्वस्तिरामघवाधार्तिन्द्रः माये अस्याकम् सहसा पन्परिष्टावघाजभूमहनिमः परादै त्रायस्वरावृकेभिर्वरोधैस्तव प्रियासः सूरिषु स्याम अनवस्वेन समश्वागदक्षम् द्वष्टा वज्रम् पुरुहो तद्युमन्तम् ब्रह्माण इन्द्रम् महरन्तो अर्कैरवर्धयन्नः देहम् तव कृष्णे यत्ते वृषणो अर्कमर्जानिन्द्रग्रावाणो अतिदिस्सजोषाः अनश्वासो जे पवजो रथा इन्द्रेषदाभ्यवर्तन्त दस्यो रे ओ